हरिः ओम्। शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्गं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। गुरुब्रह्मा गुरुविष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अयं मुहूर्तः सुमुहूर्तमस्तु। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्राबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रिं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। मम उपातदुरुतक्षेद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमहाविष्णोराज्ञाय प्रवर्तमानस्य आर्घ्यब्राह्मणतिदेवतार्थे श्वेतवराकल्पे वैवस्वतमन्वन्तरे अष्टाविंशन्महायुगे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे श्रीशैलस्य वायुप्रदेशे कृष्णा गोदावर्योर्मध्यप्रदेशे शुभे शोभने देवालय प्रांगणे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रः पुलिगोळगोत्रोद्भवस्य रञ्जितकुमारनामधेयस्य निरुपमानामधेयस्य मोक्षज्ञानामधेयस्य सह कुटुम्बानां क्षेमस्थैर्यविजयवीर्याभयायुरारोग्य अष्टैश्वर्याभिरुच्यर्थं धर्मार्थकाममोक्षचतुर्विधपुरुषार्थफलसिद्ध्यर्थं पुत्रपौत्राभिरुच्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं काशी विश्वेश्वरदेवता अनुग्रहसिद्ध्यर्थं एकादशरुद्राभिषेचनं करिष्ये। ॐ नमस्ते रुद्रमन्यवभूतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। याता ईशा शवतमा शिवं बभूव ते धनुः शिवा शरव्या यातवातया नो रुद्रमृडया। या ते रुद्रशिवा तनूरा घोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरीशन्ताभिजाकशीः। याभिशङ्गिरीशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु मां श्रीपुरुषं जगतो शिवेणावचसा त्वा गिरीशाच्छावधामसि। गदानः सर्वमिज्जगद यक्षगं सुमना असतु अज्यबोधदधि वक्ता प्रथमो दैव्योऽभिषकु अहेङ्गस्या सर्वाज्यं गन्धर्वाश्या यातु दान्यः असौ यस्ताम्रो अर्णवता बभ्लुषु मङ्गलः। ये चेमाङ्गं रुद्राभितो दिक्षु श्रिताः सहस्रशो ऐशाङ्गं हेड ईमशे असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नदहार्य उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्या सत्त्वा नोऽहं तेभ्यो करर्नमः। प्रमुज्ञा धन्वनस्त्वामुभयोरार्णीयोर्जां याचते हस्तायिषवः पराता भगवो वपा अवतत्य धनुस्त्वाङ्गं सहस्राक्षासतेषु ते निशीर्याशिल्यानां मुखा शिवो नः सुमना भव। विज्यं तनुः कपर्दिनो विशल्यो बाणवागं मुतः अनेशन्नस्येषवा अभूरस्य निषङ्गदी। या ते हेतिर्मीडुमहस्ते बभूवते तनुः तयस्मान् विश्वतश्वमा यक्ष्मया परिम्भुजः। नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरश्मानुनक्तु विश्वतः अतो या इषुधीस्तवारे अश्मन्निदेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे नान्ये दिशाञ्चावदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वदये नमो नमः। सपिञ्जरायति श्रीमते पतीनां पतये नमो नमो बभ्लोषाय विव्याधिनेन्धानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्याहेत्ये जगतां पतये नमो नमो रुद्रायाताविने क्षेत्राणां पतये नमो नमः सोताय हञ्चाय वनानां पतये नमो नमो रोहिताय तपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणीजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवाक्षतयौषीधीनां पतये नमो नमो नमः उच्चैर्घोषाय क्रन्दय देवतीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमो नमः नमः सहमानाय निव्याधिना अव्याधिनीनां पतये नमो नमः कुगुवाय निषङ्गिने क्तेनानां पतये नमो नमः निषङ्गिनाय श्रीमते तस्कराणां पतये नमो नमः वञ्चते परिवञ्चिते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः मृगावीभ्यो शिष्यद्योमष्टदां पतये नमो नमः नमः सिंहद्योरकृत्यस्ता प्रकृन्तानां पतये नमो नमः नमः उष्टीजिने गिरिचराय कुल्योनां पतये नमो नमः ईशोमद्योदन्वाभिष्यवो नमो नमः नमः आतन्वानेभ्यः प्रतिदानेभ्यश्चवो नमो नमः नमः आयश्रुद्यो विश्रुतश्चवो नमो नमः रुज्यो विद्रुतश्चवो नमो नमः आसीनेभ्यश्चयानेभ्यश्चवो नमो नमः स्वपज्यो जाग्रदुश्चवो नमो नमः नमस्तेभ्यो दावद्यश्चवो नमो नमः नमः समाभ्यः समापतिभ्यश्चवो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्चवो नमो नमः नमः अव्याधिनीभ्यो विद्यन्तेभ्यश्चवो नमो नमः उगाणाभ्यासृगं हरिभ्यश्चवो नमो नमः नमो कृष्णेभ्यो कृष्णपतिभ्यश्चवो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्चवो नमो नमः गणेभ्यो गणपतिभ्यश्चवो नमो नमः नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः नमः महाध्यक्षकुल्लकेभ्यश्चवो नमो नमः नमो हृदीभ्यो हृदेभ्यश्चवो नमो नमः नमो हृदेभ्यो रथपतिभ्यश्चवो नमो नमः सेनाभ्यासेनानिभ्यश्चवो नमो नमः कृष्णभ्यासंहृतिभ्यश्चवो नमो नमः नमस्तक्षभ्योर्दकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्चवो नमो नमः इषुकृद्यो न कृद्यन्तवो नमो नमः मृगयुभ्यः अश्वनीभ्यश्चवो नमो नमः अश्वभ्यः अश्वपतिभ्यश्चवो नमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिपिविष्टाय च नमो मीडुष्टमाय च केशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्ष्यसे च वृद्धाय च समृध्वने च अग्र्याय च वृतमाय च आशवे च धीराय च शीघ्रियाय च शीभ्याय च ऊर्म्याय च चावस्वन्याय च श्रोत्रस्याय च दीप्याय च। ॐ नमो भगवते रुद्राय ॐ नमो भगवते रुद्राय नमो ज्येष्ठाय च कनिष्ठाय च पूर्वजाय च परजाय च मध्यमाय च गल्भाय च जगन्याय च बुद्धियाय च शोभ्याय च प्रतिशर्याय च याम्याय च क्षेम्याय च उर्वर्याय च कैह्याय च श्लोक्याय च वसान्याय च वन्याय च कुक्षाय च श्रवाय च प्रतिश्रवाय च आशुषेणाय च चाशुरदाय च शूराय च चाविपिन्दिते च वर्मिणे च वरोधिने च बिल्मिने च कवचिने च श्रुताय च श्रुतसेनाय च। ॐ नमो भगवते रुद्राय ॐ नमो भगवते रुद्राय ॐ नमो भगवते रुद्राय।